शेषाचलं समासाद्य कश्यपाद्य महर्षयः वेङ्कटेशं रमानाथं शरणं प्रापुरञ्जसा कलिसन्तारकं मुख्यं स्तोत्रमेतज्जपे नरः सप्तर्षि वाक्प्रसादेन विष्णुस्तस्मै प्रसीदति। कश्यप उवाच कादिह्रीमन्त विद्यायाः प्राप्यैव परदेवता कलौ श्री वेङ्कटेशाख्य तामहं शरणं भजे। अत्रिरुवाच अकारादिक्षकारान्त वर्णैर्यः प्रतिपाद्यते कलौ स वेङ्कटेशाख्य शरणं मे उमापतिः। भरद्वाज उवाच भगवान् भार्गवी कान्तो त्यक्ताभीप्सितदायकः भक्तस्य वेङ्कटेशाख्यो भरद्वाजस्य मे गतिः। विश्वामित्र उवाच विराड्विष्णुर्विधाता च विश्वविज्ञानविग्रहः विश्वामित्रस्य शरणं वेङ्कटेशो विभुः सदा। गौतम उवाच गौरीशप्रियो नित्यं गोविन्दो गोपतिर्विभुः शरणं गौतमस्यास्तु वेङ्कटाद्रिशिरोमणिः। जमदग्निरुवाच जगत्कर्ता जगद्भर्ता जगद्धर्ता जगन्मयः जमदग्नेः प्रसन्नस्य जीवेशो वेङ्कटेश्वरः। वसिष्ठ उवाच वस्तुविज्ञानमात्रं यन्निर्विशेषं सुखं च सत्। वसिष्ठ उवाच वस्तुर्विज्ञानमात्रं यन्निर्विशेषं सुखं च सत् तद्ब्रह्मैवाहमसीति वेङ्कटेशं भजे सदा। सप्तर्षिरचितं स्तोत्रं सर्वदा यः पठेन्नरः सोऽभयं प्राप्नुयात् सत्यं सर्वत्र विजयी भवेत्। इति श्रीमत्सप्तर्षिकृतवेङ्कटेश्वर शरणागतिस्तोत्रं सन्मङ्गलानि भवन्तु।